कदाचिच्चोराणां निकरमवलोक्याभ्यपतताम् अवस्थाप्य स्वीयान् करकपटपिण्डार्थमतिकृत चरन्नेते श्वेतान् अथमिथ इहाघातयदहो विभुः सम्मोह्य प्राक् विजय इव संशप्तकगणान् अन्यत्र च चोरान् धन्यप्रवरोऽसौ शूरान् शतसङ्ख्यान् प्राप्तांसु जगांसून् एकेन तु शिष्येण आकृष्टकुठारान् निस्ताडितयूथ्यान् अद्रावयतद्राक् क्वचित् शिलाक्षटाद्रममं ससङ्गमत्यजन् अवेक्षदस्य वः पुनः कुतूहलात्तमानमन् सत्योच्छेदे स्वेच्छायातं व्याघ्राकारं दैत्यौ व्याघ्रं प्रालेयाद्रेः प्रान्ते प्राज्ञः पाणेर्लीलालेशेनास्यत् प्रापस नारायणतः शुद्धशिलात्मप्रतिमाः यासु सपद्मासहितो दोषहितः सन्निहितः पाराशर्यपरतत्त्वप्रसिद्धये तात्पर्यार्थं परमं भारतस्य व्यक्तं वक्तुं नियुनिक्ति स्म साक्षात् एनं धन्यं भुवने मन्यमानः प्लवैरपेतामवलोक्य सिन्धुं सरोजबन्धुं ततदाप्तसिन्धुं तटे निषण्णानधिकं विषण्णान् निरीक्ष शिष्यान् तरत्सयेताम् नवानरेन्द्रस्य विलङ्घिताब्धेः नवानरेन्द्रस्य विहर्तुरस्याम् इमें स्मरस्त्वत्वपशोऽन्यथास्य शक्त्यस्य शङ्केतवितौ कथं तैः जगत्प्रदीपायितगोगणाढ्ये दिवाकरे मध्वदिवाकरे च अव्यक्तरूपे श्रियमत्तजन्त्राक् सहाम्बुजास्तन्नयनाम्बुजानि वितततमतमोऽन्तं साधयन्त्या नितान्तं सदसि सदसि रेजे व्याख्यया व्यासशिष्यः सकलसमयहस्ताम्भोजबन्धाभिनन्दी शरदि शरदि चन्द्रश्चन्द्रिका सम्पदेव जननं समये समये जगतः प्रथिते समये समये दमिते सनिरा समये समये स्थितियुक्सोऽभा समये समयेष्टधिया वर्तस्वाद्यदि सर्वं दिवेदं सोनिशं स्वतन्त्रो विष्णुः उज्जासय दुष्टानां संस्कुरु साधून् गुणाभिपूर्णोऽप्यगुणमः असमोत्तमो मतोऽसौ श्रियः पतिः विश्वतो विभिन्नात्मा परमान् प्रकाममर्थान् प्रकाशयामास सेत्यादीन् समानया या नमास मायया ततया यमा नयासनानासयान यातना ललनातया प्रज्ञो राज्ञां पृथिवीपदवीं कौरवं क्षेत्रमाप्तः सस्मारथ स्वहृतिपतिद्धस्ति युद्धोत्सवानां सत्यात्माद्यैः यः परिवृतो भाविमारीचदृग्भिः विस्मेरैः स्वैः निजनृपतनो हेतुदृष्ट्याचितुष्टैः सशङ्करपदद्विजोपहृतमाप्यगोवाख्यगां गरिष्ठकदलीलसद्दशशती चतुष्कं चरन् पयः कलशपञ्चकतृकयुगाभिपूर्णं पपौ अदृष्टगतिरप्यभूनृपमण्डलैरुद्यतैः अयमेव गोविषयतोऽपि सदसि जनतार्थितो जवात पुष्पमुतफलमहो विदधे जनसुप्तिदानुपमगानसम्पदा धन्यो मह्यतनाकिनाम् अहितहृद्बाणः समोजस्य यो मध्वोध्वस्तदुरागमगृहिमकुशीकाममायामि हृत् विष्णुं विश्वजयप्रदं स हि नमन् सेव्यं तु सौख्यं मुदा दाक्षाश्रीधरम् आमयादिविरही योगी सुहृत् सर्वदा
इति भुवनविभूषणस्य भूयांसि अविगणितानि कृतान्तराणि हन्त श्रवणमननकीर्तनैरभीष्टं प्रतिदधतीत्यमराः प्रकीर्तयन्ति इति विविधगो धारावारैर्विशारदवारिदो हरिपदरतो विद्या विद्युत्प्रदीपितदिङ्मुखः भवभयमहाघर्मोत्तप्तं सदङ्घ्रिपमण्डलं सफलसुमनसान्द्रानन्दं व्यदादविपल्लवम् इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीसुमद्भविजये महाकाव्यानन्दाङ्के 10th सर्गः सम्पूर्णं। श्रीकृष्णार्पणमस्तु।